अथैकषष्टितमः सर्गः। ततस्तद्दारुणम् कर्म दुष्करम् सहसा कृतम् आचचक्षे मुनेः सर्वम् सूर्यानुगमनम् तथा भगवन् व्रणयुक्तत्वाल्लज्जया चाकुलेन्द्रियः परिश्रान्तो न शक्नोमि वचनम् परिभाषितुम् अहम् चैव जटायुश्च सङ्घर्षाद्गर्वमोहितौ आकाशम् पतितौ दूराज्जिज्ञासन्तौ पराक्रमम् कैलासशिखरे बद्ध्वा मुनीनामग्रतः पणम् रविः स्यादनुयातव्यो यावदस्तम् महागिरिम् अप्यावाम् युगपत्प्राप्तावपश्याम महीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक् क्वचिद्वादित्रघोषश्च क्वचिद्भूषणनिःस्वनः गायन्ति स्माङ्गना बह्वीः पश्यावो रक्तवाससः तूर्णमुत्पत्य चाकाशमादित्यपदमास्थितौ आवामालोकयावस्तद्वनम् शाद्वलसंस्थितम् उपलैरिव सञ्छन्ना दृश्यते भूशिलोच्चयैः आपगाभिश्च सम्बीता सूत्रैरिव वसुन्धरा हिमवांश्चैव विन्ध्यश्च मेरुश्च सुमहागिरिः भूतले सम्प्रकाशन्ते नागा इव जलाशये तीव्रस्वेदश्च खेदश्च भयम् चासीत्तदावयोः समाविशतमोहश्च ततो मूर्च्छा च दारुणा न च दिज्ञायते याम्या न चाज्ञेयी न वारुणी युगान्ते नियतो लोको हतो दग्ध इवाग्निना मनश्च मे हतम् भूयश्चक्षुः प्राप्यतु संश्रयम् यत्नेन महता ह्यस्मिन्मनः सन्धाय चक्षुषी यत्नेन महता भूयो भास्करः प्रतिलोकितः तुल्यपृथ्वी प्रमाणेन भास्करः प्रतिभातिनौ जटायुर्मामनापृच्छ्य निपपातमहीम् ततः तम् दृष्ट्वा तूर्णमाकाशादात्मानम् मुक्तवानहम् पक्षाभ्याम् च मया गुप्तो जटायुर्न प्रदह्यत प्रमादात्तत्र निर्दग्धः पतन् वायुपथादहम् आशङ्केतम् निपतितम् जनस्थाने जटायुषम् अहम् तु पतितो विन्ध्ये दग्धपक्षो जडीकृतः राज्याच्च हीनो भ्रात्रा च पक्षाभ्याम् विक्रमेण च सर्वथा मर्तुमेवेच्छन् पतिष्ये शिखराद्गिरेः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 61तमः सर्गः।